नमस्ते गणपतये। त्वमेव प्रत्यक्षम् तत्त्वमसि। त्वमेव केवलम् कर्तासि। त्वमेव केवलम् धर्तासि। त्वमेव केवलम् हर्तासि। त्वमेव सर्वम् खल्विदम् ब्रह्मासि। त्वम् साक्षादात्मासि नित्यम्। ऋतम् वच्मि, सत्यम् वच्मि। अव त्वम् माम्, अव वक्तारम्, अव श्रोतारम्, अव दातारम्, अवधातारम्, अवानोचानमवशिष्यम्, अव पश्चात्तात्, अव पुरस्तात्, अवोत्तरात्तात्, अव दक्षिणात्तात्, अवचोर्ध्वात्तात्, अवाधरात्तात्, सर्वतो माम् पाहि पाहि समन्तात्। त्वम् वाङ्मयस्त्वम् चिन्मयः, त्वमानन्दमयः।